बोलिए श्री भक्तवत्सल भगवान की जय। जय जय श्री राधे श्याम। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथाश्रुतं। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। बोलिए श्री भागवत भगवान की जय। अथ श्रीरास पंचाध्यायी अथैकोनत्रिंशोऽध्यायः। श्रीशुक उवाच भगवान् पिता रात्रिः शरदोत्फुल्लमल्लिका वीक्ष्यरन्तुं मनश्चक्रे योगमायामुपाश्रितः। भगवान् पिता रात्रिः शरदोत्फुल्लमल्लिका वीक्ष्यरन्तुं मनश्चक्रे योगमायामुपाश्रितः। तदोडुराजः ककुभः करैर्मुखं प्राच्याविलिम्पन्नरुणेन सन्तमैः सचर्षणीनामुदगाच्छुचो मृजन् प्रियः प्रियायाइव दीर्घदर्शनः। दृष्ट्वा कुमुद्वन्तमखण्डमण्डलं रमाननाभं नवकुङ्कुमारुणं वनं च तत्कोमलगोभिरञ्जितं जगौकलाम्बामदृशां मनोहरम्। निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसाः आजग्मुरन्योन्यमलक्षितोद्यमा स यत्र कान्तो जवलोलकुण्डला दुहन्त्योऽभिययुः काश्चिद्दोहं हित्वा समुत्सुकाः पयोधिसृत्य संयावम् अनुद्वास्या पराययुः परिवेशयन्त्यस्तद्धित्वा पाययन्त्यः शिशून् पयः शुश्रूषन्त्यः पतीन् काश्चित् अस्नन्त्योपास्य भोजनं लिम्पन्त्यः प्रमृजन्त्योऽन्याञ्जन्त्यः काश्च लोचने व्यत्यस्त्रवस्त्राभरणाः काश्चित् कृष्णान्तिकं ययुः तावार्यमाणाः पतिभिः पितृभिर्भ्रातृबन्धुभिः गोविन्दापहृतात्मानो नान्यवर्तन्त मोहिताः अन्तर्गृहगताः काश्चित् गोप्यो लब्धविनिर्गमाः कृष्णं तद्भावनायुक्ता दद्युर्मीलितलोचनाः दुःसह प्रेष्ठविरहतीव्रतापधुता शुभा ध्यानप्राप्ताच्युताश्लेष निर्वृत्त्या क्षीणमङ्गला तमेव परमात्मानं जारबुद्ध्यापि सङ्गताः जहुर्गुणमयं देहं सद्यः प्रक्षीणबन्धनाः। राजोवाच कृष्णं विदुः परं कान्तं न तु ब्रह्मतया मुने गुणप्रवाहो परमस्तासां गुणधियां कथम्। श्रीशुकोवाच उक्तं पुरस्तादेतत्ते चैद्यः सिद्धिं यथागतः द्विषन्नपि हृषीकेशं किमुताधोक्षजप्रियाः। नृणां निःश्रेयसार्थाय व्यक्तिर्भगवतो नृप अव्ययस्याप्रमेयस्य निर्गुणस्य गुणात्मनः। कामं क्रोधं भयं स्नेहं मैक्यं सौहृदमेव च नित्यं हरौ विदधतो यान्ति तन्मयतां हिते। न चैवं विस्मयः कार्यो भवता भगवत्यजे
योगेश्वरेश्वरे कृष्णे यत एतद्विमुच्यते ता दृष्ट्वान्तिकमायाता भगवान् व्रजयोषितः अवदद्वदतां श्रेष्ठो वाचः पीशैर्विमोहयन् श्रीभगवानुवाच स्वागतं वो महाभागाः प्रियं किङ्करवाणि वः व्रजस्यानामयं कच्चिद्ब्रूतागमनकारणं रजन्येषा घोररूपा घोरसत्त्वनिषेविता प्रतियात वजद्व्रजं नेह स्थेयं स्त्रीभिः सुमध्यमाः मातरः पितरः पुत्रा भ्रातरः पतयश्च वः विचिन्वन्ति ह्यपश्यन्तो मा क्रीड्वं बन्धुसाध्वसं दृष्टं वनं कुसुमितं राकेशकररञ्जितं यमुनानिललीलैजत्तरुपल्लवशोभितं तदेयातमाचिरं को गोष्ठं शुश्रूषध्वं पतीन् सतीः क्रन्दन्ति वत्साबालाश्च तान् पाययत दुह्यत अथवा मदभिस्नेहात् भवत्यो यन्त्रिताशयाः आगता ह्युपपन्नं वः प्रीयन्ते मयि जन्तवः भर्तुः शुश्रूषणं स्त्रीणां परो धर्मो ह्यमायया तदबन्धूनां च कल्याण्यः प्रजानां चानुपोषणं दुःशीलो दुर्भगो वृद्धो जडो रोग्यधनोऽपि वा पतिः श्रेभिर्नहातव्यो लोकेऽप्सुरभिपातके अस्वर्ग्यं मयसस्यं च फल्गुकृच्छं भयावहं जुगुप्सितं च सर्वत्र उपपत्यं कुलस्त्रिया श्रवणाद्दर्शनात् ध्यानान् मयि भावो नुकीर्तनात् न तथा सन्निकर्षेण प्रतियात् ततो गृहान् श्रीशुकोवाच इति विप्रियमाकर्ण्य गोप्यो गोविन्दभाषितं विषण्णा भग्नसङ्कल्पाश्चिन्तामापुरदुरत्ययां कृत्वा मुखान्यवसुचः स्वसनेन शुष्यद् बिम्बाधराणि चरणेन भुवं लिखन्त्यः अस्त्रैरुपात्तमशिभिः कुचकुङ्कुमानि तस्थुरमृजन्त्यौरुदुःखभरास्मतूष्णीं प्रेष्ठं प्रियेतरमिव प्रतिभाषमाणं कृष्णं तदर्थविनिवर्तित सर्वकामा नेत्रे विमृज्य रुदितोपहते स्म किञ्चित् संरम्भगद्गदगिरो ब्रुवतानुरक्ताः गोप्यौचुः मयिवं विभोर्हति भवान् गदितुं नृशंसं सन्त्यज्य सर्वविषयांस्तव पादमूलं भक्ता भजस्व दुर्वग्रहमात्यजास्मान् देवो यथादिपुरुषो भजते मुमुक्षून् यत्पत्यपत्यसुहृदा मनुवृत्तिरङ्ग स्त्रीणां स्वधर्म इति धर्मविदा त्वयोक्तम् अस्त्वेवमेतदुपदेश त्वयीशे प्रेष्ठो भवांस्तनुभृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयि रतिं कुशला स्वयात्मन् नित्यप्रिये पतिसुतादिभिरार्तिदैकिं तन्नः प्रसीद परमेश्वरमास्मच्छिन्द्या आसामृतां त्वयि चिरादरविन्दनेत्रे चित्तं सुखेन भवता परितं गृहेषु यन्निर्विशत्युतकरावपि गृह्यकृत्ये पादौ पदं न चलतस्तव पादमूलाद्यामः कथं व्रजमथो करवाम किं वा सिञ्चाङ्गनस्त्वद्धरामृतपूरकेण हासावलोकगलगीतजहृच्छयाग्निं नो चेद्वयं विरहजाग्न्युपयुक्तदेहा ध्यानेन याम पदयो पदवीं सखेदे यर्ह्यम्बुजाक्ष तव पादतलं रमाया दत्तक्षणं क्वचिदरण्यजनप्रियस्य यस्प्राक्ष्म तत्प्रभृति नान्यसमक्षमङ्ग स्थातुं त्वयाभिरमितावत् पारयामः श्रीर्यत्पदाम्बुजरजश्चकमे तुलस्या लब्ध्वा विवक्षसि पदं किल भृत्यजुष्टं यस्यास्ववीक्षणकृते न्यसुरप्रयासस्तद्वद्वयं च तव पादरजः प्रपन्ना तन्नः प्रसीद वृजिनार्दनतेऽङ्घ्रिमूलं प्राप्ता विसृज्य वसतीस्त्वदुपासना सा त्वत्सुन्दरस्मृतनिरीक्षण तीव्रकाम तप्तात्मनां पुरुषभूषण देहि दास्यं वीक्ष्यालकावृतमुखं तव कुण्डलश्रीगण्डस्थलादरसुधां हसितावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षश्रियैकरमणं च भवाम दास्या कास्त्र्यङ्गते कल्पदायत मूर्छितेन सम्मोहितार्यचरितान्न चले त्रिलोक्यां त्रैलोक्यसौभगमिदं च निरीक्ष्य रूपं यद्गो द्विजद्रुममृगाः पुलकान्यबिभ्रन् व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथादिपुरुषः सुरलोकगुप्ता तन्नो निधेहि करपङ्कजमार्तबन्धो तप्तस्तनेषु च शिरस्सु च किङ्करीणां श्रीशुकोवाच इति विक्लवितं तासां श्रुत्वा योगेश्वरेश्वरः प्रहस्य सदयं गोपीरात्मा रामोऽप्यरीरमत्
ताभिः समेताभिरुदारचेष्टिता प्रिये क्षणोत्फुल्लमुखेभिरच्युतः उदारः सद्विजकुन्ददीधितिर्व्यरोचतैडाङ्कैवोडुभिर्वृतः उपगीयमान उद्गायन् वनिता सतयूथपः मालां बिभ्रद वैजयन्तीं व्यचरन्मण्डयन् वनं नद्याः पुलिनमाविश्य गोपीभिर्हिमबालुकं रेमे तत्तरलानन्द कुमुदामोदवायुना बाहुप्रसारपरिरम्भकरालकोरूनीविस्तनालभननम्रनखाग्रपातैः क्षेल्यावलोकहसितैर्व्रजसुन्दरीणाम् उत्तम्बयन् रतिपतिं रमयाञ्चकार एवं भगवता कृष्णाल्लब्धमाना महात्मनः आत्मानं मे निरे स्त्रीणां मानिन्योऽभ्यधिकं भुवे तासां तत्सौभगमदं वीक्ष्यमानं च केशवः प्रसमाय प्रसादाय तत्रैवान्तरदीयत। ओम स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवतो रासक्रीडावर्णनं नामैकोनत्रिंशोऽध्यायः। श्रीकृष्णार्पणमस्तु। ततश्चाविर्भूत् साक्षात् श्रीरमा भगवत्परा रञ्जयन्ती दिशः कान्त्या विद्युत्सौदामनीयता कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। त्रिंशोऽध्यायः। श्रीशुकोवाच अन्तर्हिते भगवती सहसैव व्रजाङ्गनाः अतप्यंस्तमचक्षाणाः करिण्य इव यूथपं गत्यानुरागस्मितविभ्रमेक्षितैर्मनोरमालापविहारविभ्रमैः आक्षिप्तचित्ताः प्रमदा रमापतेस्तास्ता विचेष्टागृहुः सदात्मिकाः गतिस्मितप्रेक्षणभाषणादिषु प्रियाः प्रियस्य प्रतिरूढमूर्तया आसावहं त्वित्यबलास्तदात्मिका निवेदिषुः कृष्णविहारविभ्रमाः गायन्ते उच्चैरमुमेव संहता विचिक्युरुन्मत्तकवद्वनाद्वनं पप्रच्छुराकाशवदन्तरं बहिर्भूतेषु सन्तं पुरुषं वनस्पतीन् दृष्टो वा कच्चिदस्वत्थप्लक्षणग्रोधनो मनः नन्दसूनुर्गतो हत्वा प्रेमहासावलोकनैः कच्चित् कुरवकाशोक नागपुन्नागचम्पकाः रामानुजो मानिनीनामितो दर्पहरस्मृतः कच्चित् तुलसी कल्याणि गोविन्दचरणप्रिये सह त्वालिकुलैर्बिभ्रदृष्टस्तेति प्रियोच्युतः मालत्यदर्शिवः कच्चिन्मल्लिके जातियोथिके प्रीतिं भोजनयन् यातः करस्पर्शेन माधवः च्यूतप्रियालपनशासनकोविदार जम्बर्कबिल्वबकुलाम्रकदम्बनीपाह्येन्ये परार्थभवका यमुनोपकूला संसन्तु कृष्णपदवीं रहितात्मनाम्नः किं ते कृतं क्षितितपोवत केशवाङ्घ्रिं स्पर्शोत्सवोत्पुलकिताङ्गरुहैर्विभासे अप्यङ्घ्रिसम्भवौरुक्रमविक्रमादव आहो वराह वपुषः परिरम्भरेण अप्येण पत्न्युपगतः प्रिययेह गात्रैस्तनवन्दृशां सखिसुनिर्वृतिमच्युतो वः कान्ताङ्गसङ्गकुचकुङ्कुमरञ्जिताया कुन्दस्रजः कुलपतेरिहवातिगन्धा बाहुं प्रियांशोपधाय गृहीत पदमो रामानुजस्तुलसिकालिकुलैर्मदान्धै अन्वीयमान इव वस्तरवः प्रणामं किं वाभिनन्दति चरणप्रलयावलोकैः पृच्छते मालता बाहूनप्याश्लिष्टा वनस्पते नूनं तत्करजस्पृष्टा बिभ्रत्युत्फुलकान्यहो इत्युन्मत्तवचो गोप्याः कृष्णान्वेषणकातराः लीला भगवतस्तास्ता ह्यनुचक्रुस्तदात्मिकाः कस्याश्चित् पूतनायन्त्याः कृष्णायन्त्यपि वत्स्तनं तोकायित्वा रुदत्तन्या पदपदाहञ्छकटायतीं दैत्यायित्वा जहारान्याम् एका कृष्णार्भभावनां रिङ्गयामास काप्यङ्घ्रीकर्षन्ति घोषनिस्वनैः कृष्णरामायिते द्वे तु गोपायन्त्यश्च काश्चन वत्सायतीं हन्ति चान्या तत्रैका तु बकायतीम् आहूय दूर्गायदवद कृष्णस्तमनुकुर्वतीं वेणुं कुडन्तीं क्रीडन्तीं मन्यासन् सन्ति साध्विते कस्यांश्चित् स्वभुजं नस्य चलन्त्याः पराननु कृष्णोऽहं पश्यत गतिं ललितामिति तन्मनाः महाभैष्टवातवर्षाभ्यां तत्राणं विहितं मया इत्युक्त्वैकेन हस्तेन
यतन्युन्निन्ददेम्बरम् आरुह्यैकापदाक्रम्य शिरस्याः परां नृप दुष्टा हे गच्छ जातोऽहं खलानां न दण्डदृक् तत्रैकोवाच हे गोपादावाग्निं पश्यतोल्बणं चक्षुंस्यास्वपि विदद्वम्बो विधास्ये क्षेममञ्जसा बद्धान्यया सृजा काचित् तन्वी तत्र उलूखले भीता स्वदृक्विधायास्यं भेजे भीतिविडम्बनम् एवं कृष्णं पृच्छमाना वृन्दावनलतास्तरून् व्यचक्षतवनोद्देश्ये पदानि परमात्मनः पदानि व्यक्तमेतानि नन्दसूनोर्महात्मनः लक्ष्यन्ते हि ध्वजाम्भोज वज्राङ्कुशयवादिभिः तैस्तैः पदैस्तत्पदवीमन्विच्छन्त्योग्रतो बलाः वध्वाः पदैः सुपृक्तानि विलोक्यार्ताः समब्रुवन् कस्याः पदानि चैतानि याताया नन्दसूनुना अंसन्यस्तप्रकोष्ठायाः करेणोः करिणा यथा अनयाराधितो नूनं भगवान् हरिरीश्वरः यन्नो विहाय गोविन्दः प्रीतो यामनयद्रहः धन्या अहो अमीयाल्यो गोविन्दाङ्घ्र्यब्जरेणवः यान् ब्रह्मेशोरमा देवी दधुर्मूर्धगनुत्तये तस्याया मुनिनः क्षोभं कुर्वन्त्युच्चैः पदानि यत् यैकापहृत्य गोपीनां रहो भुङ्क्तेच्युतादरं न लक्ष्यन्ते पदान्यत्र तस्या नूनं तृणाङ्कुरैः खिद्यत्सुजाताङ्घ्रितला मुन्निन्ये प्रेयसीं प्रियः इमान्यधिकमग्नानि पदानि वहतो वधूं गोप्या पश्यत कृष्णस्य भाराक्रान्तस्य कामिनः अत्रावरोपिता कान्ता पुष्पहेतोर्महात्मनः अत्र प्रसूनावचयः प्रियार्थे प्रेयसा कृतः प्रपदाक्रमणे एते पश्यता सकले पदे केशप्रसादनं त्वत्र कामिन्या कामिना कृतं तानि चूडयता कान्तामुपविष्टमिह ध्रुवं रेमे तया चात्मरत आत्मा रामोऽप्यखण्डितः कामिनां सन्दर्शयन् दैन्यं स्त्रीणां दैवदुरात्मनाम् इत्येवं दर्शयन्त्या ताश्चेरुर्गोप्यो विचेतसा तां गोपीमनयत् कृष्णो विहायान्या स्त्रियो वने सा च मेने तदात्मानं वरिष्ठं सर्वयोषितां हित्वा गोपी कामयाना मामसौ भजते प्रियः ततो गत्वा वनोद्देशे प्रादृप्ता केशवमब्रवीत् न पारयेऽहं चलितुं नयमां यत्र ते मनः एवमुक्तः प्रियामाः स्कन्धः आरुह्यतामिति ततश्चान्तरदधे कृष्णः सापधूरन्वतप्यत हा नाथ रमणप्रेष्ठ क्वासि क्वासि महाभुज दास्यास्ते कृपणाया मे सखे दर्शय सन्निधिम् अन्विच्छन्त्यो भगवतो मार्गं गोप्यो विदूरतः ददृशुः प्रियविश्लेषमोहितां दुःखितां सखीं तया कथितमाकर्ण्य मानप्राप्तिं च माधवात् अवमानं च दौरात्म्यात् विस्मयं परमं ययोः ततो विशन्वनं चन्द्रज्योत्स्ना यावद्विभाव्यते तमः प्रविष्टमालक्ष्य ततो निववृतुः स्त्रियः तन्मनस्कास्तदालापास्तद्विचेष्टास्तदात्मिकाः तद्गुणानेव गायन्त्यो नात्मागाराणि सस्मरुः पुनः पुलिनमागत्य कालिन्द्या कृष्णभावनाः समवेता जगुः कृष्णं तदा गमनकाङ्क्षिताः। ओम स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां कृष्णान्वेषणं नाम 300 श्रीकृष्णार्पणमस्तु। ततश्चाविर्भूत् साक्षात् श्रीरमा भगवत्परा रञ्जयन्ती दिशः कान्त्या विद्युत्सौदामनी यथा कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाथैकत्रिंशोऽध्यायः। गोप्यऊचुः जयति तेऽधिकं जन्मना व्रजः श्रयतेन्दिरा सस्वधत्रिः दयितदृश्यतां दिक्षुतावकाश त्वयि धृतासवस्त्वां विचिन्वते शरदुदासये साधुजातसत् सरसिजोदर श्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरद निघ्नतो नेह किं वदा विषजलाप्ययाद् व्यालराक्षसात् वर्षमारुताद् वैद्युतानलात् वृषमयात्मजात् विश्वतो भयात् ऋषभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवान् नखिल देहिनाम् अन्तरात्मदृक् विखन सार्थितो विश्वगुप्तये सखौ देवान् सात्वतां कुले विरचिता भयं वृष्णिधुर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिनः श्रीकरग्रहं व्रजजनार्तिहन् वीरयोषितां
निज जन स्मय ध्वंसन स्मित भज सखे भवत् किंकरी स्मनो जलरुहाननं चारु दर्शय प्रणत देहिनां पापकर्षणं त्रिडचरानुगं श्रीनिकेतनं फाडिफाडार्पितं ते पदाम्बुजं कृणुकुचे सुनः कृन्धिरिच्छयं मधुरया गिरा वल्गुवाक्यया बुद्धमनोज्ञया पुष्करे क्षणः विधिकरीरिमा वीरमुह्यति रधरसीधुना प्याययस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदातचं भुवि गृह्णन्ति ते भूरिदा जना प्रहसितं प्रिय प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो या हृदि स्पृशः कुहकनो मनः क्षोभयन्ति चलसि यद्व्रजाच्चारयन् पशून् नलिनसुन्दरं नाथ ते पदं शिलतृणाङ्कुरैः सीदतीति नः कलिलतां मनः कान्त गच्छति दिनपरीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहुर्मनसि नः स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं सन्तमञ्चते रमणनस्तनेश्वर्पयाधिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मरणं नृणां वितरवीरनस्ते धरामृतम् अटति यद्भवानह्निकाननं त्रुटिर्युगायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जडौदीक्षतां पक्ष्मकृदृशां पतिसुतान्वय भ्रातृबान्धवा नखिलविरङ्गते त्यच्युतागता गतिविदस्तवोद्गीतमोहिता कितवयोषितः कस्त्यजिन्निसि रहसि संविदं हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदुरः श्रियो वीक्ष्यधाम ते मुहुरतिस्पृहा मुह्यते मनः व्रजवनौकसां व्यक्तिरङ्गते वृजिनहन्त्र्यलं विश्वमङ्गलं त्यजमनाक्षणस्त्वत्स्पृहात्मनां स्वजनहृद्रुजां यन्निषूदनं यत्ते सुजातचरणाम्बुरुहंस्तनेषु भीतासनै प्रियदधीमहि कर्कशेषु तेनाटवीमटसि तद्व्यथतेन किंस्वित् कूर्पादिभिर्भ्रमति धीर्भवदायुषां नः। ओम स्वस्ति श्रीमद्भागवते महापुराणे परमहंस संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नामैकत्रिंशोऽध्यायः श्रीकृष्णार्पणमस्तु। श्री ओम ततश्चाविर्भूत साक्षात् श्रीरमा भगवत्परारञ्जयन्ती दिशाकान्त्या विद्युत्सौदामनि यथा कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। अथ द्वात्रिंशोऽध्यायः श्रीशुकोवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदोषस्वरं राजन् कृष्णदर्शनलालसा तासामाविर्भूच्छौरी स्मयमानमुखाम्बुजः पीताम्बरधरः स्रग्वी साक्षान्मन्मथमन्मथः
तं विलोक्यागतं प्रेष्ठं प्रीत्युत्फुल्लदृशो बलाः उत्तस्थुर्युगपत्सर्वास्तनवः प्राणमिवागतं काचित् कराम्बुजं सौर्यजग्रहेञ्जलिना मुदा काचिद्दधार तद्बाहुं मनसे चन्दनरूषितं काचिदञ्जलिना गृह्णात् तन्वीताम्बूलचरवितम् एका तदङ्घ्रिकमलं तप्तास्तनयोरधात् एका भ्रुकुटिमापद्य प्रेमसंरम्भविह्वलाघ्नैतैवैक्षतकटाक्षेपैः सन्दष्टदशनच्छदा अपराणि विशदृग्भ्यां जुषाणा तन्मुखाम्बुजम् अपीतमपि नातृप्यतस्तच्चरणं यथा तं काचिन्नेत्ररन्ध्रेण हृदकृत्य निमील्य चापुलकाङ्ग्युपगुह्यास्ते योगीवानन्दसम्प्लुता सर्वास्ताः केशवालोकपरमोत्सवनिर्वृताः जहुर्विरहजं तापं प्राज्ञं प्राप्य यथा जनाः ताभिर्विधूतशोकाभिर्भगवानच्युतो व्रतः व्यरोचिताधिकं तात पुरुषः शक्तिभिर्यथा ताः समादाय कालिन्द्या निर्विश्य पुलिनं विभु विकसत्कुन्दमन्दारसुरभ्यनिर्षट्पदं शरच्चन्द्रांशुसन्दोहध्वस्तदोषातमः शिवं कृष्णाया हस्ततरलाचितकोमलबालुकं तद्दर्शनाह्लादविधूतहृद्रुजो मनोरथान्तं हृदयवथायुः स्वैरुद्धरीयैः कुजुकुङ्कुमाङ्कितैरचीकृपन्नासनमात्मबन्धवे तत्रोपविष्टो भगवान् स ईश्वरो योगेश्वरान्तर्हृदि कल्पितासनः चकासगोपी परिषद्गतार्चितस्त्रैलोक्यलक्ष्मीकपदं वपुर्दधत् सवाजयित्वा तमनङ्गदीपनं सहासलीलेक्षणविभ्रमभ्रुवा संस्पर्शनेनाङ्गकृताङ्घ्रिहस्तयोः संस्तुतैः शतकुपिता भवाशिरे गोप्य ऊचुः भजतोऽनुभजन्त्येक एक एतद्विपर्ययं नो भयांश्च भजन्त्येक एतन्नो ब्रूहि साधुभोः श्रीभगवानुवाच विधो भजन्ति ये सख्या स्वार्थैकान्तोद्यमाहिते न तत्र सौहृदं धर्मं स्वार्थार्थं तद्दिनान्यथा भजन्ते भजतो ये वै करुणाः पितरो यथा धर्मो निर्वादोत्तर सौहृदं च सुमध्यमाः भजतोऽपि न वै केचित् भजन्त्य भजतः कुतः आत्मा रामः ह्याप्तकामः कृतज्ञा गुरुद्रुहः नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीषामनुवृत्तिवृत्तये यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतो न वेद एवं मदर्थोज्झितलोकवेद स्वानां हिवो मय्यनुवृत्तये बला मया परोक्षं भजतादिरोहितम् आसूयितुम् अर्हति तत्प्रियं प्रियाः न पारयेऽहं निर्वद्य संयुजां सुसाधुकृत्यं विबुधायुषापि वह या मा भजन् दुर्जरगृह शृङ्खला संवृश्य तदवः प्रतियातु साधुना। ओं स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपी सान्त्वनं नाम 32 श्रीकृष्णार्पणमस्तु। श्री ततश्चाविर्भूत् साक्षात् श्रीरमा भगवत्परारञ्जयन् तीर्थः कान्त्या विद्युत्सौदामणि यथा कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाथ 33 श्रीशुकुवाच इत्थं भगवतो गोप्यः श्रुत्वा वाचः सुपेशलाः जहुर्विरहजं तापं तदङ्गोपचिताशिषः तत्रारभत गोविन्दो रासक्रीडामनुव्रतैः स्त्रीरत्नैरन्वितः प्रीत्यैनोन्याबद्धबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपीमण्डलमण्डितः योगेश्वरेण कृष्णेन तासां मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रिया यं मन्येरन्नभस्तावदविमान शतसङ्कुलं दिवौकसां सदाराणाम् औत्सुक्यापहृतात्मनां ततो दुन्दुभयो नेदुर्निपेतु पुष्पवृष्टयः जगुर्गन्धर्वपतया सस्त्रीका तद्यशोमलं वलयानां नूपुराणां किङ्किणीनां च योषितां सप्रियाणाम् अभूच्छब्दस्तु मूलो रासमण्डले तत्रादिषु सुवेताभिर्भगवान् देवकी सुता मध्ये मणीनां महिमानां महामर्कतो यथा पादन्यासैर्भुजविदद्भिः सस्मितैर्भ्रूविलासैः भज्जनमध्यैश्चलकुचपटैः कुण्डलैर्गण्डलोलैः सुद्यन्मुख्या कवररसना ग्रन्थया कृष्णबद्वो गायन्त्यस्तं तडितैवतामेकचक्रे विरेजुः उच्चैर्जगृहुर्नृत्यमाना रक्तकण्ठ्योरतिप्रियाः कृष्णाविमर्शमुदिता यद्गीतेनेदमावृतम् काचित् समं मुकुन्देन स्वरजातिर्मिश्रिताः उन्निन्ये पूजिता तेन प्रीता साधु साध्विति तदेव ध्रुवमुन्निन्ये तस्यै मानं च बहवदात् काचित् रासपरिश्रान्ता पार्श्वस्थस्य गदावृतः जग्राहबाहुना स्कन्धं स्लथद्वलयमल्लिका तत्रैकांसगतं बाहुं कृष्णस्योत्पलसौरभं चन्दनालिप्तमाग्राह्य हृष्टरोमा चुचुम्बः कस्याश्चिन्नाट्यविक्षिप्तकुण्डलत्युषमण्डितं गण्डं गण्डे सन्नदत्यादात्ताम्बूलचर्वितं नृत्यन्ती गायति काचित् कूजन्नूपुरमेखला पार्श्वस्थाच्युतहस्ताब्जं श्रान्ताधात्स्तनयोः शिवं गोप्यो लब्ध्वाच्युतं कान्तं श्रिया एकान्तवल्लभं गृहीतकण्ठस्तद्दोर्भ्यां गायन्त्यस्तं विजहरिरे करणोत्पलालकविटङ्कपोलघर्म भक्तश्रियो वलयनूपुरघोषमाद्यैः गोप्यः समं भगवतानन्दतु स्वकेश स्रस्तस्रजो भ्रमरगायकरासगोष्ठ्याम् एवं परस्परिष्वङ्गकरा विमर्श स्निग्धे क्षणोद्दामविलासहासै रेमे रमेशो व्रजसुन्दरी वीर्यधारवका स्वप्रतिबिम्बविभ्रमः तदङ्गसङ्ग प्रमुदाकुलेन्द्रिया केशान्दुकूलं कुचपट्टिकाम्बा नाञ्जा प्रतिब्रोव्योडुमलं व्रजस्त्रियो वित्रस्तमालाभरणा क्रुद्वः
कृष्ण विक्रीडितं वीक्ष्य मुमुहुः खेचरस्त्रियः कामार्दिताः सशङ्काश्च सकलो विस्मितोऽभवत् कृत्वा तावन्तमात्मनं यावतीर्गोपयोषितः रेमे सा भगवान् साभिरात्मा रामोऽपि लीलया तासामतिविहारेण श्रान्तानां वदनानि सा प्रामृजत् करुणः प्रेम्णा सन्तमेनाङ्गपाणिना गोप्यः स्फुरत्पुरटकुण्डलकुन्तलत्विड गण्डश्रियासुदितः स निरीक्षणेन मानं दधत्य ऋषभस्य जगुः कृतानि पुण्यानि तत्करुः स्पर्शप्रमोदाः ताभिर्युतः श्रमपोहितुमङ्गसङ्गघृष्टस्रजः स च कुङ्कुमरञ्जितायाः गन्धर्व पालिभिरनुद्धृता विशदवाः श्रान्तो गजीभिर्भराडिविभिन्नसेतुः सोम्भश्चलं युवतिभिः परिसिच्यमानः प्रेमिरक्षितः प्रहसतिभिरतस्ततोऽङ्गवैमानिकः कुसुमवर्षिभिरीड्यमानो रेमे स्वयं स्वरतिरत्र गजेन्द्रलीलः ततश्च कृष्णोपवने जलस्थलप्रसूनगन्धा नीलजुष्टदिक्तटे चचार भृङ्गप्रमदागणावृतो यथा मदच्युद्विरदः करेणुभिः एवं शशाङ्कान् सुविराजिता निशाः सत्यकामो निरता बलागणाः शिशेव आत्मन्यवरुद्धसौरतः सर्वाः शरत्काव्यकथारसाश्रयाः राजोवाच संस्थापनाय धर्मस्य प्रस्मायेतरस्य च अवतीर्णो हि भगवान् अंशेन जगदीश्वरः सा कथं धर्मसेतूनां वक्ता कर्ताभिरक्षिता प्रतिमाचरत ब्रह्मन् परदाराभिमर्शनं नाप्तकामो यदि पतिः कृतवान् वै युगुप्सितं किमभिप्रायेदिदं नः संशयं छिन्दी सुब्रत श्रीसुकुवाच धर्मव्यतिक्रमो दुष्ट ईश्वराणां च साहसं तेजीसां च दोषन्न दोषाय वहने सर्वभुजो यथा नैतत् समाचरेत् जातु मनसापि ह्यनीश्वरः विनश्यत्याचरन् मौढ्याद्यथा रुद्रोब्धिजं विषम् ईश्वराणां वचः सत्यं तथैवाचरितं क्वचित् तेषां यत् स्ववचो युक्तं बुद्धिमान् तत्समाचरेत् कुशलाचरिते नैषामिह स्वार्थो न विद्यते विपर्ययेण वानर्थो निरहङ्कारिणां प्रभो किमुदाखिलसत्त्वानां तिर्यङ्मर्त्यति बहुकसामीशितुश्चेषितव्यानां कुशलाकुशलान्वयव्यत्पादपङ्कजपरागनिषेव तृप्ता योगप्रभावविदुताखिलधर्मबन्धाः स्वैरं चरन्ति मुनयोऽपि न हीयमानास्तच्छेच्छया वपुषः कुत एव बन्धा गोपीनां तत्पतीनां च सर्वेषामेव देहिनां योऽन्तश्चरति सोऽध्यक्षः क्रीडनेन देहभाक् अनुग्रहाय भूतानां मानुषं देहमाश्रितः भजते तादृशी क्रीडायाः श्रुत्वा तत्परो भवेत् नासूयन् खलु कृष्णाय मोहितास्तस्य मायया मन्यमानाः स्वपार्श्वस्थान् स्वान् स्वान् दारान् व्रजौकसः ब्रह्मरात्रोपावृत्ते वासुदेवानुमोदिताः अनिच्छन्त्यो ययुर्गोप्यः स्वगृहान् भगवत्प्रियाः विक्रीडितं व्रजवधूभिरिदं च विष्णो श्रद्धान्वितोऽनुसृणुयादथ वर्णयेद्यः भक्तिं परां भगवते प्रतिलभ्य कामं हृदरोगमास्वपहिनोत्यचिरेण धीरः विक्रीडितं व्रजवधूभिरिदं च विष्णो श्रद्धान्वितोऽनुसृणुयादथ वर्णयेद्यः भक्तिं परां भगवति प्रतिलभ्य कामं हृदरोगमास्वपहिनोत्यचिरेण धीरः। ओम स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडा वर्णनं नाम 33 श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः। ततश्चाविर्भूत साक्षात् श्रीरमा भगवत्परा रंजयन्ती दिशः कान्त्या विद्युत्सौदामनी यथा। आपने अभी रास पंचाध्यायी के अंतर्गत श्रीमद् भागवत महापुराण के अंतर्गत रास पंचाध्यायी के 5 अध्याय का श्रवण किया है, जिसका अंततोगत्वा यह निष्कर्ष निकलता है। फलश्रुति में श्री सुखदेव जी महाराज कहते हैं कि यह जो भगवान की रास क्रीड़ा है, रासलीला है, इस भगवान की मंगलमयी रासलीला का जो भी श्रद्धा भक्ति के साथ पाठ करता है अथवा श्रवण करता है, उसको भगवान की भक्ति प्राप्त होती है। भक्तिम पराम भगवती प्रतिलभ्य कामम, उसको प्रेम प्राप्त होता है, भगवत चरणानुराग प्राप्त होता है, और हृदय रोग मास्वपहिनोत्यचिरेण धीरः, और उसके जो है हृदय संबंधी जो रोग होते हैं, जो विकार होते हैं, वह हृदय संबंधी विकार भी उसके दूर होते हैं। क्योंकि यह जो रास पंचाध्यायी है, यह श्रीमद् भागवत महापुराण का हृदय कहा गया है। यह हृदय है और उसे भगवान के वैकुंठ धाम की प्राप्ति होती है। जय जय श्री राधे श्याम।